आकाशवाणी का ये रांची केंद्र है। आइए अब सुनते हैं संस्कृत कार्यक्रम सुर भारती, जिसके अंतर्गत आज आप सुनेंगे वार्ता। वार्ता का विषय है संस्कृत वाङ्मय वास्तुशास्त्रम। वार्ताकार हैं डॉक्टर धनंजय वासुदेव। वाङ्मये वास्तुशास्त्रम्। वास्तुशास्त्र विद्या प्राच्य भारतीय समाजे लोकविद्या रूपेण प्रचलिता आसीत्। सर्वविधे विकासे भारतीय वास्तुविद्यायाः विशिष्टं महत्त्वम् अस्ति। भारतीय दृष्ट्या वास्तुनिर्माणं न केवलं निर्मितमात्रं भवनमात्रं वा, अपितु तस्य धर्मार्थ काम मोक्ष पुरुषार्थ संपादने ऐहिक पारलौकिकाभ्युदय संसाधने च निमित्तमत एकत्र सौंदर्य संपन्ना स्थिरता सापि न केवलं भवनादीनां गृहादीनां वा, अपितु समस्तस्यापि परिवारस्य आयुः आरोग्यैश्वर्यमयी समृद्ध शांतिदायिनी वंशवर्धिनी विकसतेः अपरत्र च श्रौत स्मार्त कर्म फल पूर्णतायाः साधिका। भारतीय वास्तुविद्यायाः निदर्शनं सर्वप्रथमं वेदेषु एव प्राप्यते। वास्तुविज्ञानस्य मूलाधारः स्थापत्यवेदः। अथर्ववेदस्य उपवेदः, अतः वास्तुविज्ञानस्य सैद्धान्तिकविवेचनं निर्माणविधीनां च सर्वाधिकः प्राचीनः अंशः अथर्ववेदे समुपलभ्यते। वास्तुशास्त्रं गृहविषयकं शास्त्रं वर्तते। गृहनिर्माणे भूमिलक्षणं, भूमिपरीक्षणं, दिग्ज्ञानं, मासनक्षत्रादि विचारः वास्तुशास्त्रस्य विषयोऽस्ति। वास्तोरर्थः भवनं भूखण्डो वा गृहनिर्माणस्य स्थानं। मनुष्यवसतियोग्यं स्थानं वास्तु स्मर्यते। एतदतिरिक्तं मानवः स्वकीय सुविधार्थं भवन निर्माणं येषां केषाम् अपि वस्तूनाम् उपयोगः करोति तद् वस्तु अपि वास्तु भवति। विश्वकर्म वास्तुशास्त्रानुसारेण इष्टिका, शिला, वृक्षः, कीलादीनि सर्ववस्तूनि वास्तुसंज्ञावन्ति भवन्ति। वस्तुतः भारतीय स्थापत्य कला एवं आवास देवालय नगरादि निर्माणस्य सिद्धान्तानां प्रतिपादकं शास्त्रं वास्तुशास्त्रं कथ्यते। निवासयोग्या भूमिः वास्तु इति संज्ञाता तद्विषयकं शास्त्रं वास्तुशास्त्रमिति। वास्तुपदस्य निष्पत्तिः संस्कृतस्य वस निवासे धातोः संजाता अस्ति, यस्यार्थो निवासकरणं विद्यते। वसन्ति प्राणिनो यस्मिन् इति वास्तुः तत्सम्बद्ध शास्त्रं वास्तुशास्त्रमिति शब्दकल्पद्रुम निर्देशः। अर्थात यत्र प्राणिनां निवासः संभवति तादृशी भूमिर्वा भवनं वा वास्तु इति। अनया दृष्ट्या प्राणिनो यत्र निवसन्ति तेषाम् अर्थे तदेव वास्तु वर्तते। जलचराणां कृते जलमेव वास्तु, पक्षिणाम् अर्थे तेषां नीडमेव वास्तु। गृहरचना योग्या अविच्छिन्ना भूमिः वास्तु इति अमरकोशे निर्दिष्टम्। वास्तुशास्त्रं गृहनिर्माणस्य विज्ञानम् इति कथ्यते। बृहत् संहितायाम् उक्तं यत् ब्रह्मणा विश्वकर्म प्रभृतयः शिल्पदेवताः सृष्टाः ये चैमां स्थापत्य विद्यां जगति प्रसारितवन्तः। पौराणिक परंपरायां वास्तुपुरुषस्य उत्पत्ति कथा प्रसिद्धा। वास्तुपुरुषः भूमेः अधिष्ठाता देवता। शब्दार्थ भानौ, पद्मचंद्र कोशे, शब्दस्थोः महानिधौ, शब्दार्थ चिंतामणौ इत्यादिषु ग्रंथेषु वास्तुपदार्थः वासयोग्या भूमिः अथवा गृह निर्माण योग्या भूमिः इत्थं रूपेण स्वीकृतः। इत्थं सामान्यतः निवास योग्या भूमिरेव वास्तु विद्यते। भवनानां विन्यासः, आकलनं, रचना च परिवर्तनशीला प्रौद्योगिकी रुच्यनुसारं मानव भावान् संतोषयितुं समस्त भेदाः तर्कसंगत निर्माणस्य कला विज्ञान प्रौद्योगिक्योः सम्मिश्रणम् इत्यादि समस्त घटकानि वास्तुकलायाः परिभाषायाम् आगतानि भवन्ति। वास्तुशास्त्रमेकं सुपरिचितं प्राचीनं विज्ञानं वरीवर्तते, यस्मिन् अस्माकं सांस्कृतिक निधीनां भवन निर्माण विधीनां च समुल्लेखो वर्तते। वास्तुः केवलं भवनस्य मानचित्रं नास्ति, अपितु भवन निर्माणे सा भूमिः कीदृशी वर्तते, भवन निर्माणे शिलान्यास निर्माणानां पालनं कृतं न वा, येन अस्माकं जीवनं सुसमृद्धं स्यात्, एतत् सर्वं वास्तु विवेचनाधिकृतम्। वास्तुशास्त्रे मानव जीवनस्य दैनिक क्रियाकलापानां तथा विचारधारायाः एकं प्रतिरूपं दृश्यते।
पुराणेषु वर्णितायां गृहनिर्माणकलायां तत्कालीनसमाजस्य समृद्धिस्तथा बौद्धिकविकासस्य परिचयो द्रष्टुं शक्यते। वास्तुशास्त्रं गृह मंदिर नगरादीनां सर्वेषां रचनाविज्ञानम्। संस्कृतसाहित्ये अनेकेषु ग्रन्थेषु प्राचीना वास्तुकला विशदं प्रतिबिम्बिता दृश्यते। वेदादारभ्य रामायण महाभारत पुराणादिषु वास्तुसम्बद्धाः उल्लेखाः प्राप्यन्ते। अनेके शास्त्रग्रन्थाश्च विशेषतः वास्तुनिर्माणविधिं प्रतिपाद्य रचिताः। प्राचीनकाले भवननिर्माणे प्राकृतिकतत्त्वसाम्यरक्षणं, दिशानुसारी विन्यासः, सुशान्तिजनकः परिसरसृष्टिश्च अभिलषिता। अतएव अद्यापि भवननिर्माणशास्त्ररूपेण वास्तुविद्या प्रासङ्गिकत्वं धारयति। भारतीय वास्तुशास्त्रे मुख्यस्त्रयो विभागाः सन्ति, यथा देवप्रासादवास्तुः, मन्दिरवास्तुः इति अर्थः। राजप्रासादवास्तुः राजकीयवास्तु इति वा। अत्रैव नगरवास्तुरपि विचारो भवति, यतो नगराणि प्रायशो राजभिरेव संस्थापितानि भवन्ति स्म। तदनन्तरं ग्रामवास्तुविचारकोटिम् आगच्छति। एतेषु त्रिष्वपि विभागेषु देवस्य, राज्ञः, साधारणजनस्य च स्थितिम् अभिलक्ष्य विचाराः प्रवर्तिताः सन्ति। भारतीय परंपरायां वास्तुशास्त्रं ऋषिभिः मनीषिभिः परमोत्कृष्टज्ञानद्वारा आविर्भूतमेव स्वीक्रियते। प्राचीनतमेषु संस्कृतसाहित्येषु वेदेषु अपि वास्तुविषये संकेताः दृश्यन्ते। वेदमन्त्रेषु वास्तुसम्बन्धिविवरणं प्राप्यते। ऋग्वेदे विविधमण्डलस्य नानाविधसूक्तेषु नैकेषु वास्तुवास्तव्यशब्दानां स्पष्टतया उल्लेखाः दरीदृश्यन्ते। अथर्ववेदे वास्तुविद्यायाः अपेक्षाकृतम् अधिकं ज्ञानं प्राप्यते। अथर्ववेदे वास्तुशास्त्रीयशब्दानां प्रयोगाः लभ्यन्ते। अथर्ववेदस्य शालानिर्माणसूक्तं महत्त्वपूर्णं वर्तते। प्राचीनकाले वास्तुकला सर्वासां कलानां जननी कथ्यमाना आसीत्, किन्तु वृते परिवर्तनेन सह सम्प्रति सम्बद्ध व्यवसायानां विभाजनं तद्वत् स्थानं सुरक्षितं न प्रतिभाति। वास्तुकला सम्बन्धे एतदपि कथितम् अस्ति यत् भवनानाम् अलङ्करणं विना अधिकं किमपि नास्ति। वास्तुकला सभ्यतायाः चिह्नम् अपि प्रतिपादितम्। प्राचीन भारतीय राजनीतिशास्त्रे अपि वास्तुविद्यायाः प्रयोगः प्रतीयते। कौटिल्येन स्वकृते अर्थशास्त्रे वास्तुशब्दस्य प्रयोगो अतीव विशदार्थे विहितोऽस्ति। तन्मतानुसारं गृहस्य क्षेत्रम्, आरामः, बन्धः, सेतुः, भवनं, तडागः, पुष्करण्यादीनि स्थानानि वास्तुशब्देन व्यवह्रियन्ते। वास्तुद्वारा विज्ञाप्यते यत् सामान्यजनस्य निवासभवनमेव न, अपि तु राजभवनं, प्रासादः, ग्रामः, नगरं, रथ्या, मार्गः, प्रकारः, परिखा, मन्दिरं, मण्डपः, यज्ञवेदी, सभागृहं, कूपः, तडागः, वापी, स्तूपादीनि निर्माणानि सन्ति यत् मानवनिवासाय अभीष्टजनानां, देवानां वा निवासस्थानादिरूपेण भवति। कौटिल्यार्थशास्त्रे नगरनिर्माणं, दुर्गविधानं, गृहनिर्माणं च वर्णितानि सन्ति। तत्र राजधानी नगरस्य आयोजना, वर्गीकरणं च तथा दुर्गनिर्माणस्य प्रकाराः निर्दिष्टाः। शुक्रनीतिसारे तथा अन्ये नीतिग्रन्थेषु अपि प्रासाद, सेतु, नगरादीनां निर्माणविज्ञानं वास्तुविद्या इत्युपनाम्ना उल्लिखितः दृश्यते। वाल्मीकिरामायणे अयोध्यानगरीम् आरभ्य लंकापुरी पर्यन्तं सुविस्तृतानि नगर वर्णनानि प्राप्यन्ते। अयोध्यायां राजमार्ग व्यवस्था, प्रासाद श्रृंखला, उपवनादिकं च सुशोभनं दर्शितुं लंकापुर्यां सुवर्ण निर्मित गृहाणि वर्णितानि। महाभारते इंद्रप्रस्थनगरे मायासुर निर्मितं चित्रप्रासादं प्रसिद्धमस्ति, यत्र दुर्योधनः जलस्थल भ्रान्त्या मूढो जातः इति कथा श्रूयते। पुराणादिषु संकलितानां वास्तुशास्त्रोपदेशकानां विस्तृतसूचिभिः वास्तुशास्त्रस्य परम्परायाः प्राचीनता प्रमाणी भवति। अत्र पुराणेषु प्रदत्तानाम् उल्लेखानां वास्तुविद्याचार्याणाम् उल्लेखो विधीयते। मत्स्यपुराणे वास्तुशिल्पिनः भूमिचयनं, भूमिपूजनं, मण्डलविभागः, गृहनिर्माणविधिः वर्णितम्। अग्निपुराणेऽपि प्रासाद लक्षण निर्देशः, गृहप्रवेशादि शुभाशुभ निर्णयः च विद्यते। बृहत् संहितायां वास्तुविद्याध्यायः अस्ति, यत्र
नगरवास्तुः, भवनवास्तुः, भूमिनिर्देशः, गृहद्वारप्रवेशः, अष्टाङ्गवास्तुमण्डलविभागाश्च इत्यादयः सिद्धान्ताः प्रतिपादिताः। कालान्तरं प्राप्य वास्तुविद्या स्वतन्त्रशास्त्रस्वरूपेण अनेकैः आचार्यैः विकसिती क्रियते स्म। तत्र केचन मूर्धन्याः वास्तुशास्त्रग्रन्थाः। मयमतं वास्तुशास्त्रं देवालय गृह प्रासाद पुरवास्तुविधानस्य प्रामाणिकग्रन्थः इति स्वीकार्यते। मयमतस्य विषयविस्तारः अत्यन्तं व्यापकः। भूमिपरीक्षा, भूमिलक्षणनिर्णयः, गृहमन्दिरादिकानां विभागः, आयाममाननिर्घाटनं, वास्तुपुरुषमण्डलनिर्देशः, प्रतिमाशिल्पविधिः इत्यादयः अध्यायशः निरूपिताः। मानसारशास्त्रेण सह मयमतग्रन्थस्य घनिष्ठसम्बन्धोऽस्ति। मानसारशिल्पशास्त्रं प्राचीनतमदक्षिणवास्तुग्रन्थेषु गणनायोग्यं मन्यते। मानसारे देवालयनिर्माणस्य सूक्ष्मसूत्राणि, मूर्तिकलानिर्देशः, राजप्रासादप्राकारादीनां विवेचना, वृक्षारोपण, जलाशयनिर्माणादिकं च सम्यक् प्रतिपादितम्। समराङ्गणसूत्रधारग्रन्थः वास्तविकतया स्थापत्यशास्त्रविषयकः ज्ञानकोशः इति वर्ण्यते। अस्य विस्तृतस्य ग्रन्थस्य प्रथमभागे भवननगरादीनां योजना, भूस्थापनं, द्वारविधानं, निर्माणक्रमे सुलभकार्यक्षेत्रनिर्णयश्च विवृतः। अनन्तरं देवालयशिल्पस्य पृथगध्यायाः सङ्कलिताः सन्ति। मूर्तिकला, हस्तमुद्राविचारः, वास्तुयोगः इत्यादयोऽपि विषयाः निरूपिताः। अपराजितपृच्छा इति ग्रन्थे स्थापत्यकलायाः अनेके अध्यायाः विवेचिताः। अत्र ग्रामनियोजनं, शिलानिर्बन्धः, मन्दिरवास्तुः, गृहवास्तुः, प्रतिमालक्षणम्, उद्यानकला प्रभृतयः अध्यायाः पृथग्रूपेण सन्निविष्टाः सन्ति। वास्तुशास्त्रप्रदीपिकायां विधिचक्रं, वास्तुदोषनिरूपणं, गृहक्रीडाविचारः, पारिहारिकप्रक्रियादयः संक्षेपतः आलोकिताः। विश्वकर्मप्रकाशः, राजवल्लभः, शिल्परत्नं, शिल्पप्रकाशः, मानसोल्लासः इत्यादयः ग्रन्थाः विभिन्नप्रदेशीयपरम्परासु प्रसिद्धिम् उपगताः। वास्तुशास्त्रस्य सांस्कृतिकं महत्त्वम् अतुल्यम् अस्ति। धार्मिकजीवने अपि वास्तुशास्त्रस्य भूमिका वर्तते। वास्तुशास्त्रं स्थाप्य वेदः इति अपि उच्यते, यतो हि शिल्पकर्मणः पारमार्थिकं स्वरूपम् अन्विष्य प्राचीनाः ऋषयः तदुपवेदरूपेण अवोचन्। देवालयनिर्माणे तु विशेषतः वास्तुनियमाः पालनीयाः। प्रत्येकं देवालयं विशिष्टमण्डलरूपेण रचितं भवति। धार्मिकदृष्ट्या देवालयनिर्माणसंस्कारे वास्तुशास्त्रं परमावश्यकम् इति अवगम्यते। भारतीयचिन्तनपरम्परायां पञ्चमहाभूतानि पृथिवी, आपः, अग्निः, वायुः, आकाशश्च सर्वस्य आधारतत्त्वानि मन्यन्ते। एतेषां सन्तुलनमेव सृष्टेः स्वास्थ्यकारणम्। अतः वास्तुशास्त्रे भवननिर्माणे एते पञ्चतत्त्वसंयोगाः साम्येन अवश्यं विचार्यन्ते इति निगद्यते। वस्तुतः भारतीयवास्तुशास्त्रं न केवलं गृहनिर्माणकौशलस्य अपितु समग्रस्य भारतीयजीवनदर्शनस्य, धर्मसंस्कृतेः च साङ्गोपाङ्गप्रतिबिम्बरूपेण अवभासते। वेद, ब्राह्मण, उपनिषद, इतिहास, पुराण, स्मृत्यादिषु यथाकालं यथामात्रं यानि यानि वास्तुसम्बद्धानि सूत्राणि, आख्यानानि, विधिनिर्देशाश्च उपलभ्यन्ते, तानि सर्वाणि मिलित्वा स्थापत्यवेदस्य दृढं शास्त्रीयाधारं निर्माय प्राचीना ऋषिमनीषिणः मानवनिवासस्य आध्यात्मिक, सांस्कृतिक, भौतिक समन्वयामाधारं संस्थापयामाशुः इति शम्। श्रोताओं, अभी आप सुन रहे थे संस्कृत कार्यक्रम सुर भारती के अंतर्गत संस्कृत वार्ता। वार्ता थी संस्कृत वाङ्मय वास्तुशास्त्रम। वार्ताकार थे डॉक्टर धनंजय वासुदेव।